ॐ श्री गणेशाय नमः। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मया वह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमपुहवये श्रीमहादेवीरजुषतां। कांशोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं। चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये। अलक्ष्मीर्मे नश्यतां तां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्या फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिनाशः। प्रादुर्भूतोऽसुरास्तेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिं च समृद्धिं च सर्वां निर्गुण मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासय मे कूले मातरं पद्ममालिनी। आपः सृजन्तु सिक्ताग्नि चिकीलित्वा मे गृहे। नीचदेवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मया वह। आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मया वह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्येष्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे। भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। तत्सत् महालक्ष्मी अर्पणमस्तु।